श्री शरी एवं शरीभार्या स्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जन प्रख्यं नीलजीभूतसन्निभं छायामार्तण्ड सम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णां जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चर मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत तस्य शौरेः कृता पीडा न भवति कदाचन। ॐ शनिभार्या नमामि ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नमानि शनिभार्यायाः नित्यं जपति यः पुमान् तस्य दुःखाः विनश्यन्ति सुखसौभाग्यवर्धते।